గుడ్ మార్నింగ్ టు ఆల్ ఈరోజు సుందరకాండ శ్లోకాలు చదువుకుందాం జయ గురు అండి అందరికీ నమస్కారం శ్రీరామ రామ రామే తి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామ నామ వరా ఓం నమో నమ సుందరకాండ ఈరోజు పారాయణంలో మనం యాభై ఎనిమిదవ సర్కలో నూట మూడవ శ్లోకం నుండి నూట ముప్పై ఐదవ శ్లోకం వరకు పారాయణం చేసుకుందాం అథ మామ్రవీత్ సీత గృహ్యతమయత్త మణిరేణ మహాబాహు రామస్వహు బహుమన్యతే వరారోహ మణిప్రవరమద్భుతం అద్భుతం ప్రాయచ్చత్తు పరమోద్విఘ్న वाचा मां सन्धिदेशः ततस्तस्यै प्रणम्याहं राजपुत्र्यै समाहितः प्रदक्षिणं परिक्रामम् इहाप्युद्गतमानसः उतोऽहं पुनरेवेदं निश्चित्यमनसा तया हनुमन्मम वृत्तान्तं वक्तुमर्हसि राघवे यथा श्रुत्यैव न चिरात् भौ रामलक्ष्मणौ सुग्रीवसहितौ वीरौ उपेयातां तथा कुरु यद्यन्यथा भवेदेतत् द्वौ मासौ जीवितं मम न मां द्रक्षसि काकुत्सो म्रिये सहमनाथवत् तच्छ्रुत्वा करुणं वाक्यं क्रोधो मामभ्यवर्तत उत्तरञ्च मया दृष्टं कार्यशेषमनन्तरं ततो वर्धतमेकायः तथा पर्वतसन्निभः युद्धकाङ्क्षीवनं तच्च विनाशयितुमारभे तद्वग्नं वनषण्डं तु भ्रान्तत्रस्तमृगद्विजं निरीक्षन्ते राक्षस्यो विकृताननाः मां च दृष्ट्वा वनेतस्मिन् समागम्यततस्ततः तासमभ्यागताः क्षिप्रं रावणाया चक्षिरे राजन्वनमिदं दुर्गं तव भग्नं दुरात्मना वानरेण ह्यविज्ञाय तव वीर्यं महाबला दुर्बुद्धेस्तस्य राजेन्द्र तव विप्रियकारिणः वधमाग्नापयक्षिप्रं यथासौ विलयं व्रजेत् तच्छ्रुत्वा राक्षसेन्द्रेण विसृष्टभृशदुर्जयाः राक्षसाः किं करा नाम रावणस्य मनोऽनुगाः शूलमुद्गरपाणिनां मया तस्मिन् वनोद्देशे परिघेण निषूदितं तेषां तु हतशेषाय ते, ते गत्वा लघुविक्रमाः निहतं च महत सैन्यं रावणाया चक्षिरे ततो मे बुद्धिरुत्पन्ना चैत्यप्रासादमाक्रमं तत्रस्तान् राक्षसान् हत्वा शतं स्तम्भेन वै पुनः ललामभूतो लङ्कायाः स वैविध्वंसितो मया ततः प्रहस्तस्य सुतं जम्बुमालिनमादिशत् राक्षसैर्बहुभिस्तार्धं घोररूपैर्भयानकैः तमहं बलसम्पन्नं राक्षसंव्रणकोविदं परिघेणातिघोरेण सूदयामि सहानुगं तच्छ्रुत्वा रक्षसेन्द्रस्तु मन्त्रिपुत्रान् महाबलान् पदाति पदातिबलसम्पन्नान् प्रेषयामास रावणः परिघेणैव तान् सर्वान् नयामि यमसादनं मन्त्रिपुत्रान् हतान् श्रुत्वा समरे लघुविक्रमान् पञ्चसेनाग्रगान् सूरान् प्रेषयामास रावणः तानहं सहसैन्यान् वै सर्वानेवाभ्यसूदयं ततः पुनर्दशग्रीवः पुत्रमक्षं महाबलं बहुभीराक्षसैस्तार्धं प्रेषयामास रावणः तन्तुमन्दोदरीपुत्रं कुमारं रणपण्डितं सहसाखं समुत्कान्तं पादयोश्च गृहीतवान् चर्मासिनं शतगुणं भ्रामयित्वा व्यपेशयं तमक्षमागतं भग्नं निसंयसा दसाननः तत इन्द्रजितं नाम द्वितीयं रावणसुतं संक्रुद्धो बलिनं युद्धदुर्मदं तच्चाप्यहं बलं सर्वं तञ्च राक्षसपुङ्गवं नष्टौ जसं रणे कृत्वा परं हर्षमुपागमं महातापी महाबाहुः प्रत्ययेन महाबलः प्रेषितो रावणेनैव सह वीरैर्मदोत्कटैः सोऽविषह्यं हि मां बुद्ध्वा स्वबलं चावमर्दितं ब्रह्मेणास्त्रेण स तु मां प्रा बध्नाच्छातिवेगितः रज्जुभिश्चापि बध्नन्ति ततो मां तत्र रक्षसाः रावणस्य समीपं च गृहीत्वा मामुपानयन् दृष्ट्वा सम्भाषितश्चाहं रावणेन दुरात्मना पृष्ठश्चलङ्कागमनं राक्षसानां च तं वधं तत्सर्वं च मया तत्र सीतार्थमिति जल्पितम् अस्या सन्दर्शनाकाङ्क्षी प्राप्तस्त्वद्भवनं विभो मारुतस्यौरसः पुत्रो वानरो हनुमानहम् रामदूतं च मां विद्धि सुग्रीवसचिवं कपिं सोऽहं द्यूतेन रामस्य त्वत्सकाशमिहागतः ॐ नमो हनुमते नमः